नमः संभवाय च मयो भवाय च नमः शंकराय च मस्कराय च नमः शिवाय च शिवदाय च शाम सदाशिवाय नमः काशी विश्वनाथाय नमः शुद्धाचमनीयं जलं समर्पयामि। ओं भयः पृथिव्यां भयो गदे गोपयो दिवेन्दरिचे पयोद्धाः वैश्वतेः प्रतिशाः सन्तु मय्या। ओं दधिग्रावणो वागारे कञ्जनो रससवाजिनः सुरभिनो मुखाकर प्रणवायो पुङ्गिलारिगतो दधिस्नानं समर्पयामि। पुनः शुद्धाचमनीयं जलम् अर्पयामि। घृतस्नानं मा घृतं घृतपावानः पिबतं वशां वशापावानः पिबदन्तरिक्षसः विरसि स्वाहा दिशः वन्दनान् यमामुपाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय